श्री गुरुभ्यो नमः हरि ओम ओम श्री गुरुभ्यो नमः हरि ओम ओम नमस्ते गणपतये ओम नमस्ते गणपतये ओम नमस्ते गणपतये त्वमेव प्रत्यक्षंतत्वमसि त्वमेव प्रत्यक्षंतत्वमसि त्वमेव प्रत्यक्षंतत्वमसि त्वमेव प्रत्यक्षंतत्वमसि त्वमेव प्रत्यक्षंतत्वमसि त्वमेव प्रत्यक्षंतत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् त्वं साक्षादात्मासि नित्यम् त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि ऋतं वच्मि ऋतं वच्मि सत्यं वच्मि सत्यं वच्मि सत्यं वच्मि अवत्वं माम् अवत्वं माम् अवत्वं माम् अववक्तारम् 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 अवश्रोतारम् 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 अवदातारम् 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 अवधातारम् अवधातारम् अवानुचानमवशिष्यम् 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 अवपश्चात्तात् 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 अवपुरस्तात् सर्वतो मां पाहि पाहि समन्तात्
त्वं चिन्मयः त्वं वाङ्मयस् त्वं चिन्मयः त्वं वाङ्मयस् त्वं चिन्मयः त्वमानन्दमयस् त्वं ब्रह्ममयः त्वमानन्दमयस् त्वं ब्रह्ममयः त्वमानन्दमयस् त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं प्रत्यक्षं ब्रह्मासि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि लयमेष्यति त्वं सर्वं जगदिदं त्वयि प्रत्येति सर्वं जगदिदं त्वयि प्रत्येति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं भूमिरापो नलो नीलो नभः त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वा आत्पदानि त्वं चत्वारि वा आत्पदानि त्वं चत्वारि वा त्रयातीतः त्वं गुणत्रयातीतः त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं अवस्थात्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं देहत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं कालत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यम् त्वं मूलाधारे स्थितोऽसि नित्यम् त्वं मूलाधारे स्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वं शक्तित्रयात्मकः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वां योगिनो ध्यायन्ति नित्यम् त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वम् त्वं ब्रह्मा त्वं विष्णुस्त्वम् त्वं ब्रह्मा त्वं विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वम् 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 अग्निस्त्वं वायुस्त्वं सूर्यस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वम् चन्द्रमास्त्वम्
त्वं ब्रह्मा भूर्भुवः सुवरोम् चन्द्रमास्त्वं ब्रह्मा भूर्भुवः सुवरोम् चन्द्रमास्त्वं ब्रह्मा भूर्भुवः सुवरोम् चन्द्रमास्त्वं ब्रह्मा चन्द्रमास्त्वं ब्रह्मा चन्द्रमास्त्वं ब्रह्मा भूर्भुवः सुवरोम् गणादिं पूर्वमुच्चार्य गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् मध्यमरूपम् अकारो मध्यमरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपम् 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 नादः सन्धानम् सगं हिता सन्धिः ऐषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता गणपतये नमः ॐ गणपतये नमः ॐ गणपतये नमः ॐ गणपतये नमः ॐ गणपतये नमः इन्नम् ॐ गणपतये एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्ती
चतुर्हस्तम् एकदन्तं चतुर्हस्तम् एकदन्तं चतुर्हस्तम् पाशमंकुशधारिणम् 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 रदं च वरदं हस्तैः रदं च वरदं हस्तैः रदं च वरदं हस्तैः बिभ्राणं मूषकध्वजम् बिभ्राणं मूषकध्वजम् बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरम् रक्तं लम्बोदरम् रक्तं लम्बोदरम् शूर्पकर्णकम् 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 रक्तवाससम् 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 रक्तगन्धानुलिप्ताङ्गम् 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 रक्तपुष्पैः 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 सुपूजितम् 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 भक्तानुकम्पिनम् देवम् भक्तानुकम्पिनम् देवम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् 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 आविर्भूतम् च सृष्ट्यादौ आविर्भूतम् च सृष्ट्यादौ आविर्भूतम् च सृष्ट्यादौ प्रकृते एव पुरुषात् परम् ध्यायति यो नित्यम् एवं ध्यायति यो नित्यम् एवं ध्यायति यो नित्यम् स योगी योगिनां वरः स योगी योगिनां वरः स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो व्रातपतये नमो गणपतये नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमः प्रमथपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय नमस्ते अस्तु लम्बोदरायैकदन्ताय नमस्ते अस्तु लम्बोदरायैकदन्ताय स्प्लिट् माडबारदल्लि विघ्नविनाशिने शिवसुताय विघ्नविनाशिने शिवसुताय विघ्नविनाशिने शिवसुताय श्रीवरवरदमूर्तये नमः श्रीवरवरदमूर्तये नमः श्रीवरवरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ शान्ति